तिर्जोखतामाद्यस्य बृहस्पतिर्जज्ञमिमन्तनो त्वरिष्टं जज्ञगुं समिमन्दधातु विश्वे देवास इह मादयन्तावो प्रतिष्ठा ॐ हृदयाय नमः ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासं जह्वा इव प्रवयामुज्जिहानाः प्रभानवः सिस्रतेनाकमच्छ ॐ शिरसे स्वाहा ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं सम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः ॐ शिखायै वौषट् ॐ कर्माणि ते परमणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरुर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु ॐ कवचाय हुम् ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात सम्बाहुभ्यां धमति सम्पत्त्रैर्द्याव भूमि जनयन् देव एकः ॐ नेत्रत्रयाय वौषट् ॐ मानस्तोके तनये मान आयुखिमानो गोकुमानो अश्वे खुरीरिकः मानो वीरानुद्रवामिनो बधीरेह विखमन्तः सदमितमाहवामहे ॐ अस्त्राय फट् हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्रे त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहतृष्णिः ककुप्सोचिभिः शम्यन्तु त्वा द्विपदाजाश्च तुक्पदास्त्रिपदाजाश्च षड्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः शम्यन्तु त्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदेव्याः पूर्वेखां पन्था मनुदृश्यधीरा अन्वारे भिरेरथ्यो नरश्वेन्न जगजाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो जने कृण्वन्ति विदधे खुधीराः जलपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जद्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् मनः शिवसङ्कल्पमस्तु।